नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अमेरिकाराष्ट्रे प्रवासार्थं यत्नं कुर्वतां विदेशीयानां पुरतः प्रतिसन्धिं कृत्वा अमेरिका सर्वकारः 75 राष्ट्राणाम् अप्रवासी विसा प्रवर्तनानि स्थगयितुमेव अमेरिकाराष्ट्रस्य निर्णयः। पाकिस्तान, इरान, रष्या प्रभृति राष्ट्राणि अस्मिन् स्थगितविषये अन्तर्भवन्ति। अमेरिकाराष्ट्राणां पौराणां धनानां दुरुपयोगं स्थगितुमेव एषः निर्णयः करोति इति US राष्ट्रसचिवालयविभागः प्रस्तौति। अमेरिकाराष्ट्राणां सम्पदः नूतनप्रवासिनः चूषयितुं न अवसरः लभ्येत इति सचिवालयसङ्घः न्यवेदयत्। अवबोधकालं यावत् एषः उपरोधः करिष्यतीति सर्वकारप्रतिनिधयः न्यवेदयन्। दशशत्रुलक्ष्यकेन्द्राणि एकवारेण विनाशयितुं शेषियुक्तम् आकाश ENG मिसैल् अपि भारतव्योमप्रतिरोधकेन्द्रे आगमिष्यति। अतः एव भारतस्य व्योमप्रतिरोधसंविधानं सुशक्तं भविष्यतीति प्रतिरोधमन्त्री प्रास्तौत्। यदि ऑपरेशन सिंदूर द्वि आरभते चेत् पाकिस्तानराष्ट्रेण प्रेषित तुर्की राष्ट्रस्य ड्रोन आयुधानि, चैना राष्ट्रस्य मिसैल आयुधानि च भस्मीकर्तुम् अनेन ENG मिसैल संविधानेन शक्यते। ऑपरेशन सिंदूर प्रथमे आकाश तीर इति व्योम प्रतिरोध संविधानं भारतस्य युद्ध विजये अत्यन्तम् उपकारप्रदम् आसीत्। अस्योपरि नूतन ENG मिसैल संविधानस्य आगमनं च युद्धप्रहरणविषये महत् युद्धकर्म एव प्रचलितुं शक्यते इति भारतप्रतिरोधसङ्घः विश्वासं प्रकटयति। धन्यवादः।